श्री गुरुभ्यो नमः। सर्वेभ्यो नमो नमः। मम नाम शंभुनाथः। अद्य वयं मातृकाशास्त्रविषये साधारणं ज्ञानं जानीमः। अस्माकं प्रश्नः भवति, मातृका नाम का, पाण्डुलिपिशास्त्रं किं, पाण्डुलिपिपत्रं किं, पाण्डुलिपिः का इत्यादि विषये सामान्यज्ञानम् अद्य अहम् अत्र प्रस्तौमि। तत्र प्रश्नः, का नाम मातृका। मातृशब्दस्य स्वार्थे क प्रत्यये स्त्रीलिंगे मातृका इति पदं निष्पन्नं भवति। मातृका नाम साधारणतः अक्षरं वर्णः वा इति उच्यते। अक्षराणि वर्णः वा यत्र लिख्यन्ते सा भवति मातृका। तर्हि पाण्डुपत्रं पाण्डुलिपिः का। पाण्डुवर्णयुक्तं यत् पत्रं तद्भवति पाण्डुपत्रं। पाण्डुपत्रे या लिपिः लिख्यते सा लिपि भवति पाण्डुलिपिः। पाण्डुवर्णः प्रायशः पुरातन कर्गजपत्रे, ताडपत्रे इत्यादिषु दृश्यन्ते। तत्र पाण्डुपत्रेषु भूर्जपत्रं, ताडपत्रम् इत्यादयः भवन्ति। पाण्डुलिपिः तु वयं जानीमः, नारदा देवनागरी, शारदा लिपिः, नान्दिनागरी, ब्राह्मीलिपिः इत्यादयः। तर्हि पाण्डुलिपिशास्त्रं, मातृकाशास्त्रं, हस्तलेखशास्त्रञ्च समानमेव। नाम अपरं नाम भवति इतरेषां। पाण्डुलिपिपत्रे पाण्डुलिप्यां वा लिखितविषयम् अधिकृत्य यत्र विचारः भवति तत् शास्त्रं पाण्डुलिपिशास्त्रं। नाम यस्मिन् शास्त्रे पाण्डुलिपेः, पाण्डुपत्रादिविषये इत्यादयः आलोचनाः भवन्ति, तत्र भवति तत् शास्त्रं भवति पाण्डुलिपिशास्त्रं। तर्हि म्यानुस्क्रिप्टोलॉजी किम्? तत्र उत्तरं भवति, म्यानुस् इत्युक्ते मनुष्यः, स्क्रिप्ट इत्युक्ते लेखः, किंच लोगस इत्युक्ते अस्य अर्थः भवति विज्ञानम्। अनेन अस्य अयमर्थः आयाति, मनुष्येन हस्तलिखितः यत् विज्ञानं तद्भवति म्यानुस्क्रिप्टोलॉजी। इदानीं मातृकाशास्त्रस्य विषयाः के? मातृका लेखनकलाः, मातृका लेखनसामग्र्यः, लेखने उपयुक्ताः लिपयः, भाषाश्च। चतुर्थं भवति मातृकाशास्त्रस्य लेखकः, प्रतिलिपिकारश्च। पंचमं मातृकाशास्त्रस्य लेखकस्य कालनिर्णयः। षष्ठं मातृका वंशावली ग्रंथसारश्च। मातृका संशोधनं, दोषदूरीकरणं। मातृका लिपि प्रतिलिपयः, तज्जनित पाठभेदाः। पाण्डुलिपि सर्वेक्षणं संकलनञ्च। चित्रित मातृका लिपिः, मातृका लिपि भाषा, अक्षर सौंदर्यञ्च। ग्रंथलेखने प्रतिलिपेः लेखनञ्च। मातृका लिप्याम् अंकानां संख्यानाञ्च लेखनक्रमः। मातृका दान प्रशंसा। पंचदश भवति मातृका लिपि संग्रहणं, मातृका सूची निर्माणं, मातृका वंशावली निर्माणं, मातृका संरक्षणं, अंतिमं भवति संपादनं, प्रकाशनञ्च। नाम एते विषयाः भवन्ति मातृकाशास्त्रस्य आलोचिताः विषयाः। तर्हि मातृका लेखनकला। मातृका लेखनकलायां वस्तुतः भेदद्वयं भवति। प्रथमं भवति आधारसामग्र्यः, द्वितीयं तावत् लेखकाः। पुनः आधारसामग्रीषु प्रस्तरखण्डाः, धातवः, दण्डाः, काष्ठानि, पशुचर्मणि, गजदन्ताः, तृणानि, पेपिरस्, घण्टिका, लेखिका, घुण्टा, यजुवलः इत्यादयः भवन्ति। लेखकाः कीदृशाः भवन्ति? तत्र शास्त्रे उच्यते, सर्वदेशाक्षरभिज्ञः, सर्वभाषाविशारदः, लेखकः कथितो राज्ञः, सर्वाधिकरणेषु वै।
मेधावी वाक्पटुर्धीरो लघुहस्तो जितेन्द्रियः परशास्त्र परिज्ञाता एष लेखक उच्यते। लेखकस्य वैशिष्ट्यं, लेखकस्य गुणविषये अयं श्लोकः। इदानीं लेखनसाधनानि विविधानि पत्रादीनि, मातृकापत्रं यत् पूर्वं मया उक्तमासीत् तद्विषये अधुना प्रस्तूयते। तालपत्राणि, तत्र तालपत्रेषु तालपत्रस्य भेदद्वयं भवति। प्रथमं तावत् खरतालपत्राणि, द्वितीयं भवति श्रीतालः पत्राणि। खरतालः पर्णानि बहु कोमलानि भवन्ति, चित्रे दृश्यते एव। श्रीतालः पर्णानि विशालकारः सुयोग्यानि भवन्ति। भूर्जपत्राणि तालपत्रतुलनया एतत् दीर्घस्थायी भवति, न तथा चिरात् भञ्जनं लभते। तत्र अस्य स्थानं भवति पंजाब, हिमाचल प्रदेश, किञ्च उत्तरभारते अस्य प्रयोगः अधिकः भवति। कर्गजं, कर्गलम् इति तत्र मातृकाशास्त्रे क्वचित् दृश्यते, कर्गलम् इति अपरं नाम। तत्र कर्गजस्य कृते आङ्ग्लभाषायां पेपर् इति कथ्यते। प्रायेण 13 शताब्देः पूर्वकालीनाः ग्रन्थाः न प्राप्यन्ते। 13 शताब्देः अनन्तरं याः मातृकाः प्राप्यन्ते ताः मातृकाः कर्गजपत्रे प्रायशः लभ्यते, तस्य पूर्वं तु नास्ति। इदानीम् अगरुत्वक्, बटपत्तनस्थ प्राच्यविद्यामन्दिरे ब्रह्मवैवर्तपुराणस्य एकः ग्रन्थः अगरुत्वचि लिखितः सुरक्षितो विद्यते। चित्रे अगरुत्वक् दृश्यते। तत्र अगरुत्वक् प्रायशः वृक्षात् निष्कास्य शुष्कीकरणात् अनन्तरं लोहमयी घुण्ट्याद्वारा तस्य उपरि वर्णाः लिख्यन्ते। इदानीं तुलापत्रं, कार्पासवस्त्रस्य जीर्णवस्त्राणां संयोगेन तुलापत्रस्य निर्माणं भवति। पुराकाले अस्य पर्यायवाचित्वेन पट, पटिका, कार्पासिकपटिका, कार्पासिकपटा इत्यादयः लभ्यन्ते। प्रायशः सातवाहनकालीन समये तुलापत्रस्य अधिकः प्रचारः आसीत्। सातवाहनराज्यानां बहुषु ग्रन्थाः तुलापत्रे लिखिताः वर्तन्ते। पुनः चर्मणः उपरि मातृकाः लिख्यन्ते स्म। बौद्धग्रन्थेषु तस्य साधारणत्वेन उल्लेखः। बौद्धग्रन्थे चर्मणः उपरि मातृकालेखनकला तत्र लिखितः वर्तते। मुघलसमये अस्य प्रचारः अभूत् इति कथ्यते। प्रायशः अस्माकं भारते यदा मुघलसाम्राज्यस्य उत्थानः आसीत् तदारभ्य चर्मणः उपरि मातृकाः लेखनम् आरब्धम् आसीत्। अनन्तरं ताम्रपत्रं, शिलालेखं। वयं जानीमः तत्र यदा राज्यालये राजा किमपि आदेशं ददाति तत् ताम्रपत्रेषु, शिलापत्रखण्डेषु च लिखितः वर्तन्ते। प्राचीनभारते दानादीनां लेखने, शासकीय लेखनेपि अस्य व्यवहारः क्रियते स्म। अनन्तरं काष्ठं, क्वचित् काष्ठस्यापि पट्टिकार्थः चित्रकर्मण्य उपयोगो भवति। काष्ठस्य उपरि मातृकालेखनमपि प्राप्यते। चित्रे काष्ठस्य उपरि लिखिता मातृका वर्तते। इदानीं मातृकापत्रं, मातृका आधार वयं ज्ञातवन्तः, परन्तु मातृका लेखनी सामग्र्यः कीदृशः भवन्ति तद् वयं जानीमः। आदौ आगच्छति घुण्टा। घुण्टा इति भाषाशब्दः, आङ्ग्लभाषायां ग्लेजर् इति कथ्यते। प्राच्यविद्यामन्दिरे अस्य उपकरणस्य प्रदर्शनं कृतमस्ति। घुण्टा प्रायशः लोहमयी पट्टी भवति, लोहमयी दण्डः भवति। तस्य अग्रभागः सूचिकारूपेण व्यवहारं क्रियते। ताडपत्रेषु तस्य उपरि घुण्टाद्वारा ग्रन्थलिपि लिख्यते स्म।
अनन्तरं ग्रन्थलिपि यदा तत्र लिखितः जाता तस्य उपरि मसीना लेपनं क्रियते। इदानीं लेखनी, इयमपि लेखनस्य उपयोगिनी, अनया काष्ठमयी लोहमयी वा लेखनी सूच्यते। दक्षिणभारते श्रीलंका म्यानमारादिषु लोहमय्या लेखन्या समुत्कीर्णत्वं साध्यते स्म तालपत्रस्य उपरि। चित्रे वर्तते। तृतीयमस्ति आली, ओढ्यू इति प्रादेशिकशब्दः संस्कृते आली शब्दात् समायातः। आली लेखनीरूपेण व्यवहारं क्रियते स्म। आलेः चित्रम् अत्र अस्ति। प्रकारः कर्कट वर्तुल साधनं कंपाश सदृशं साधनं वर्तुलाकृतीनां निष्पादनार्थम् अयुक्तं भवति। प्रकार सदृशानां वर्तुलादीनाम् आकृतीनां निर्माणम् अनेन सम्पाद्यते। पुनः कंबिका, इदं सरलं साधनं न वर्तुलं वंशवृक्षस्य ब्याम्बूवृक्षस्य पट्टिकीयं भवति, अतएव कंबिकेति कथ्यते। वंशवृक्षतः कंबिका निर्माणं भवति। युगवलः यजुवलः इति प्रादेशिकभाषायाम् उच्यते। लोहमयी पट्टिका एषा लेखनीरूपेण व्यवहारं क्रियते स्म। पुनः कर्तनी इति शब्दस्य व्यवहारः इति वयं जानीमः। कर्तन्यः व्यवहारः कथं भवति, तत्र मातृकालेखनेपि कर्तन्यः व्यवहारः आसीत्। कर्तनी इति प्रसिद्धं साधनं लोहमयं ताम्रमयं वा इदं साधनं कर्गजपत्रादीनां कर्तनार्थम् उपयुक्तं भवति। प्रायशः ताडपत्रादिषु भूर्जपत्रादिषु अगरुत्वचि पुनः कर्गजपत्रलेखनसमये अस्य उपयोगः अधिकम् आसीत्। मसीभाजनं, लेखनसमये लेखन्या मसीपत्रे पुनः पुनः आर्द्रीकरणं कृत्वा लेखनं भवति स्म, अतः अस्य आवश्यकता अस्ति। मसीभाजने वस्तुतः मसी भवति, वर्णस्य टङ्कनात् अनन्तरं लोहमयी पट्टिका घुण्ट्याद्वारा वा यदा वर्णाः लिख्यते अनन्तरं तस्य उपरि मसीलेपनं क्रियते। पुनः आर्द्रीकरणं, पुनः लेपनं, पुनः आर्द्रीकरणं, पुनः लेपनं, एवं क्रमेण मातृकालेखनम् आसीत्। इदानीं मातृकायाः भेदाः। गण्डी मातृका, यः मातृका स्थूला किंच दीर्घः भवन्ति, किंच दैर्घ्यप्रस्थादि अस्य समानं भवति, सा भवति गण्डी मातृका। गण्डी आकृतिविशिष्टा भवति। प्राचीनकाले बहवः मातृकाः एतादृशाः आसन्। पुनः कच्छपि मातृका, नाम्ना एव ज्ञायते कच्छपि, कच्छपाकृतिविशिष्टा मातृका। अस्याः मध्यभागः स्थूलः भवति, किंच प्रान्तभागः संकीर्णः भवन्ति। येन अस्य आकारः कच्छपाकृति विशिष्टा भवन्ति। वर्तुलाकारः, त्रिकोणाकार वा दृश्यन्ते, एषा मातृका चित्रे दृश्यते, कच्छपि मातृका। पुनः मुष्टि मातृका, मुष्टि नाम्नैव ज्ञायते मुष्टि, एकमुष्टि परिमिता या मातृका सा भवति मुष्टि मातृका। लोकभाषायां मुष्टि नाम गुट्का इति। एषा मातृका मुष्टिग्राह्या भवति। सम्पूर्णानन्द संस्कृत विश्वविद्यालये अधुनापि मुष्टिमातृका वर्तते। सम्पुटफलकं, मातृकोपरि काष्ठनिर्मितं फलकं दृश्यते। एषा मातृका प्रधानतया कर्गजपत्रे लिखिता वर्तते। सम्पुटफलकं भवति काष्ठनिर्मितफलकम्, उपरि भागः काष्ठनिर्मितम्, अन्तिमभागः अपि काष्ठनिर्मितं। मध्ये कर्गजपत्रं कर्तयित्वा लिखित्वा तत्र अन्ते छिद्रं कृत्वा बन्धनं क्रियते। छेदपाटी मातृका, यस्यां मातृकायां पत्रसंख्या अत्यल्पा वर्तते, किंच लघ्वी भवति, सा मातृका भवति छेदपाटी मातृका। चित्रे दृश्यते। हस्तव्यंजन रूपेण तत् व्यवहारं क्रियते स्म। नाम व्यवहारं तु हस्तव्यंजन रूपेण न भवति, आकृति हस्तव्यंजन सदृशः भवति। इदानीं लेखनशैलीभेदन मातृका पुनः अष्टधा भवति। आकृतिभेदन मातृकायाः भेदः वयं ज्ञातवन्तः। इदानीं लेखनशैलीभेदन अपि मातृकायाः अष्टभेदाः भवन्ति। प्रथमं तावत्
त्रिपाठ मात्रिका त्रिपाठ मात्रिका वा। या मात्रिका त्रिपाठ मात्रिका विशिष्टा, पाठ विशिष्टा, प्रथम पाठः द्वितीय पाठः तृतीय पाठः सा मात्रिका भवति त्रिपाठ मात्रिका। पुनः पंचपाठ मात्रिका, शूण्डाकार मात्रिकाः, स्वचित्र पुस्तकं, स्वर्णाक्षरलिपिः, रजताक्षरलिपिः, सूक्ष्माक्षरलिपिः, स्थूलाक्षरलिपिः। त्रिपाठ पंचपाठ नाम त्रिपाठ मात्रिका लेखन समये पत्रे यदा त्रिपाठं भवति, फर्स्ट पैराग्राफ, सेकेंड पैराग्राफ, थर्ड पैराग्राफ, तादृशाः मात्रिका भवन्ति त्रिपाठ मात्रिका। पंचपाठ मात्रिका अपि समाना एव। सचित्र पुस्तकं नाम मात्रिकायाः पार्श्वे अपि लिखितं वर्तते, अन्ते अपि लिखिता वर्तते, उपरि अपि लिखिता वर्तते, पार्श्वे अपि, कुत्रापि तत्र स्थानमेव न लभ्यते। तादृशः मात्रिकाः सचित्र पुस्तकम् इति कथ्यते। पुनः स्वर्णाक्षरेण या लिपिः लिख्यते यस्यां मात्रिकायां सा मात्रिका भवति स्वर्णलिपि मात्रिका, स्वर्णाक्षरलिपि मात्रिका। एवं किंच रजताक्षरेण लिखिता मात्रिका रजताक्षर मात्रिका। यह मात्रिका अति सूक्ष्म रूपेण लिख्यते सा सूक्ष्माक्षरलिपिः मात्रिका। पुनश्च स्थूल रूपेण लिख्यते चेत् स्थूलाक्षरलिपिः मात्रिका। धन्यवादः। एतदेव आसीत्। पुनः मात्रिका विषये इतोपि अधिकाः विषयाः वर्तन्ते। मात्रिकाः वंशावली निर्माणं, मात्रिकाः संकलनं, मात्रिकायाः सम्पादनम् एवं विविधाः प्रश्नाः भवन्ति। अद्य प्रायशः मात्रिकायाः सामान्य रूपं, मात्रिकायाः आकृति, मात्रिकाणाम् आकृतिः कीदृशी भवन्ति, पुनश्च मात्रिका लिपिः, मात्रिका लेखने विविधः सामग्र्यः कीदृशः भवन्ति इत्यादि विषये एव लघु प्रस्तुतवान् अहं। धन्यवादः।